ओम गणपते नमः। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुनवाच ओम जायसी चेत्कर्मणस्ते माता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चेत्य येन श्रेयो अहमाप्नुयात्। श्री भगवानुवाच लोके अस्मिन् द्विविधात् निष्ठा पुरा प्रोक्ता मया नघ। ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां न कर्मणा मनारंभा नैष्कर्म्यं पुरुषो अश्नुते न च संन्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत कार्यते ह्रावशः कर्म सर्वः प्रकृतिजैर्गुणे। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रिये कर्मयोगं सक्तः स वशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्रा कर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः। यज्ञार्थात् कर्मणो अन्यत्र लोके अयं कर्म बंधना तदर्थं कर्म कौन्तेय मुक्त संग समाचर। स यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यध्वमेश वो अस्पृष्ट काम दुःख देवान् भावयता नेन ते देवा भावयन्तु वह परस्परं भावयन्तः श्रेयः परं वाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञ भाविता तैर्दत्तान् प्रदायभ्यो यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषे भुञ्जते ते त्वघं पापात् ये पच्यन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। यज्ञात् भवति पर्जन्यो यज्ञ कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्यादात्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थ व्यापाश्रयः। तस्मादसक्तः सतं कार्यं कर्म समाचार अशक्तो हराचरण कर्म परमाप्नोति पुरुषः। कर्मणेव हि संसिद्धिमाश्रिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यददाचरिते श्रेष्ठस्तद देवतरो जनः स यत्प्रमाणं कुर्ते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तं वाप्तव्यं वर्त एव च कर्मणि। यदि ह्राहं न वर्तेयं जातु कर्मण्यत्यन्द्रितः मम वर्तमान वर्तन्ते मनुष्या पार्थ सर्वशः। उसी देयुरुमेत लोका न कुर्यां कर्म चेदहं शंकरस्य च कर्ता स्यामुपहन्यामिमा प्रजा। सक्ता कर्मण विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तश्चिकेषु लोकसंग्रहं। न बुद्धिभेदं जनयेद ज्ञानं कर्मसंगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्त समाचरण। प्रकृति क्रियमाणानि गुणे कर्माणि सर्वशः अहंकार मूढ़ात्मा कर्ता हमीति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते। प्रकृतिर्गुणसम्मूढ़ा सज्जन्ते गुणकर्मसु तान् कृतन्विदो मन्दान् कृतन्विन्न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यं नुतिष्ठन्ति मानवा श्रद्धावन्तो अनसूयन्तो मुच्यन्ते ते अपि कर्मभिः। ये
ये ते तदभ्यसूयन्तु नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। इंद्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तो तयोर्न वशमागच्छेतो ह्रास्य परिपन्थिनो श्रेयान् स्वधर्मो विगुण परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह। अर्जुनवाच अत केन प्रयुक्तो अयं पापं चरति पुरुषः अनिच्छन्नपि वासने बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवात् महासनो महापाप्मा विधेयेन मिह वैरिणम् धूमेना व्रियते वह्निर्यथादर्शोन्मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणा नलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात्त्वमिन्द्रियाण्यादौ नियम्य भर्तर्षभ पापमानं प्रयहि ह्रोनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मा विद्यायां योगशास्त्रे